हे मुरारे हे नाथ नारायण वासुदेव गोविंद नाम संकीर्तनम गोविंद गोविंद ओम हरि ओम सशिर्पदम प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये यस्य स्मरणभक्ताय पारिषद्यापरसदं लिङ्गं लिङ्गं निजगरं विश्वसेनं नमाश्रये व्यासस्वशिष्यनत्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे गुरुराजं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिलये वासिष्ठाय नमो नमः हरिकाराय सिद्धाय रुद्राय परमात्मने सदैवरूपरूपाय विश्ववे सर्वविष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैष्णवाय नमः धर्मानशेषेण पावनानि च सर्वतः सान्तरमं पुनरेवाक्यमाचरन् उवाच विवेकं दैवतं लोके किं वा येयं परायणं सुरन्तमानवा शुभं को धर्म सर्वधर्माणां भवतः परमो मदः किं जगन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीकृष्णोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सुरनाम सहस्रेण पुरुषः सददोतिरः तमेव चार्चयं नित्यं भक्त्या पुरुषमव्ययं ध्यायन्तुवन्नमस्य च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतमहोद्भवम् एष मे सर्वधर्माणां धर्मो जगन्मो नमः पुण्डरीकाक्षं प्रवैरज्ञेन परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यत्परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो यत्पिता यतः सर्वाणि भूतानि भवन्त्यादिवागमे यस्मिन् च प्रलयं यान्ति पुनरेवैलक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणु पावभयावहं यानि नामानि गौणानि विद्यादानि महात्मनः ऋषिभिः परिदीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः सन्दोनुश्रुतदा देवो भगवान् दैवकीसुतः अमृतां सुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाग्रयन्तस्य सान्दैर्देवी युज्यते विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्विजयसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् हरिश्चन्द्रः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां सुरभवो भानुर्बीजं देवकीनन्दनस्य चेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दगी चक्रीरिति यदं शारदधातार इति अस्त्रं तथा भवानि रक्षोभे इति नेत्रं प्रसामासामनसामये इति कवचम् आनन्दं परब्रह्मेति योनिः दुदुःसुदर्शनकाल इति कन्दर श्रीविश्वरूप इति ध्यानम् विष्णुप्रियये ध्यानम् श्रीयोदण्डप्रदेशे मोक्षिकानां आनन्दीन पुण्यादयता संगवाणी मुकुन्द गोपालव्यस्य नाभिर्यसूर्यं नयते तरणा वासा शिरोद्रमुखमभिरनो
तं यस्य विश्वं सुरनरदतो भूरि गन्धर्वदैत्यैः चित्रं रम्यं यदेदं त्रिभुवनपुरुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं रश्मिकान्तं कमलनयनं योगीन्द्रं वन्दे विष्णुं भवभयकरं सर्वलोकैकनाथं वेदस्य